श्री गोदा स्तुति ही। श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सनिधत्तां सदा हृदि। श्री विष्णु चित्त कुल नंदन कल्पवल्लीम श्री रंगराज हरिचंदन योग दृश्याम साक्षात् क्षमां करुणया कमलामिवान्याम् गोदाम् अनन्य शरणः शरणं प्रपद्ये। श्री विष्णु चित्त कुल नंदन कल्पवल्लीम श्री रंगराज हरिचंदन योग दृश्याम साक्षात् क्षमां करुणया कमलामिवान्याम् गोदाम् अनन्य शरणः शरणं प्रपद्ये। वैदेशिक श्रुति गिरामपि भूयसीनां वर्णेषु माति महिमानहि मादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमणिनूपुरसिञ्जितानां गोदे त्वमेव जननि त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविधेहि। कृष्णान्वयेन दधतीं यमुनानुभावम् तीर्थैर्यथावदवगाह्य सरस्वतीं ते गोदेविकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनाम् अस्मादृशाम् अपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाम्ना तंत्री निनाद मधुरैश्च गिरां निगुंभैः शोणाधरेऽपि कुचयोरपि तुंगभद्रा वाचां प्रवाह निवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः गोदे किमद्भुतमिदं यदमी स्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः मातः समुत्थितवतीम् अधिविष्णुचित्तम् विश्वोपजीव्यमृतं वचसा दुहानां तापच्छिदं हिमरुचेरिव मूर्तिमन्यां सन्तः पयोधि दुहितुः सहजां विदुस्त्वाम् तातस्तु ते मधुबिदस्तु तिलेशवश्यात् कर्णामृतैस्तुतिशतैरनवाप्तपूर्वम् त्वन्मौलिगन्धसुभगाम् उपहृत्य मालाम् लेभे महत्तरपदानुगुणम् प्रसादम् दिक्दक्षिणापि परिपक्तिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वम् निद्राळुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवती व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः
नागेश यस्सुतनुपक्षिरतः कथं ते जातस्वयं वरपतिः पुरुषः पुराणः एवं विधा समुचितं प्रणयं भवत्याः संदर्शयन्ति परिहासगिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौळेः हित्वा भुजान्तरगतामपि वैजयन्तीम् पत्युस्तवेश्वरिमितः प्रतिघातलोलाः बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयं गमापि रागान्वितापि ललितापि गुणोत्तरापि मौळिस्रजा तव मुकुन्द किरीटभाजा गोदे भवत्यधरिता खलु वैजयन्ती त्वन्मौळिदामनि विभो शिरसा गृहीते स्वच्छन्दकल्पित सपीतिरस प्रमोदाः मञ्जुस्वना मधुलिहो विदधु स्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषम् विश्वाय मानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौळिमालाम् चूडापदेन परिगृह्य तवोत्तरीयम् मालामपि त्वदळकैरधिवास्य दत्ताम् प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलाळकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौळिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवा ददति त्वदीयानि आकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकीम् न्यूनाधिकत्वसमता विशदैर्विवादैः दूर्वादळप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्द्रियाः आसीदनुज्झितशिखावळकण्ठशोभम् माङ्गल्यदं प्रणमतां मधुमैरिगात्रम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नाथं त्वया कमलया च समेयिवांसम् मातश्चिरं निरविशन् निजमाधिराज्यम् मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनि जनेऽप्यभिरक्षणार्थम् रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिदानम् रङ्गे तटिद्गुणवतो रमयैव गोदे कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विषविनाशसुधानदीं त्वाम् सन्तः प्रपद्य शमयन्त्यचिरेण तापान् जातापराधमपि माम् अनुकम्प्य गोदे
गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्य निर्भरतया जननी कुमारम् स्तन्येन वर्धयति दष्टपयोधरापि शतमखमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिस्रग्भिराकृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः शतमखमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिस्रग्भिराकृष्टनाथा विलसतु हृदि गोदा विष्णुचित्तात्मजानः इति विकसित भक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् भक्तिगोदास्तुतिम् यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवाम् शाश्वतीम् अभ्युपैष्यन् इति विकसित भक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् भक्तिगोदास्तुतिम् यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवाम् शाश्वतीम् अभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।